श्रीमद् वाल्मीकिरामायणं सुन्दरकाण्डं चतुर्थः सर्गः। लङ्कायां वामपादप्रथम निपेक्षणपूर्वं प्रविशन् हनुमान् नागदान्तर्वाद्यमानना नानावादित्राति शृण्वन् अनेकविधायुधारीमूलफलं विलोकयन् शान्तःपुरम् आविवेश। स निर्जित्य पुरीं लङ्कां श्रेष्ठां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः। अद्वारेण महावीर्यः प्राकारमवबुत् पुप्लुवः पुप्लुवे निशिलङ्का महासत्त्वो विवेश कपिकुञ्जरः। प्रविश्य नगरीं लङ्कां कपिराज हितं करः चक्रे तपादं सव्यं च शत्रूणां स तु मूर्धनि। प्रविष्टसत्त्वसम्पन्नो निशाया मारुतात्मजः स महापतमास्ताय मुक्तपुष्पा विराजितं। ततस्तु तां पुरीं लङ्कां रम्यामभिययौ कपिः हसितोत्कृष्टनिनदैः तूर्यगोपपुरस्कृतैः वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः। गृहमेघैः पुरी रम्या बभासे गौरिवाम्बुदैः। प्रज्ज्वाल तदा लङ्का रक्षोगणगृहैः शुभैः सिताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः। वर्धमानगृहैश्चापि सर्वतः शुचिभूषितैः तां चित्रमाल्याभरणा कपिराजहितङ्करः। राघवार्ते वरन् श्रीमान् ददर्श च ननन्द च भवनाद् भवनं गच्छन् ददर्श कपिकुञ्जरः। विविधाकृतिरूपाणि भवनानि ततस्ततः शुश्रावरुचिरं गीतं त्रिस्थानस्वरभूषितं स्त्रीणां मदनविद्वानामिद्दानां दिवी चाप्सरसामिव शुश्रावकाञ्चीनिनदं नूपुराणां च निस्वनं सोपाननिनदां शापि भवनेषु महात्मनाम् आस्फोटितनिनादांश क्षेदि ततस्ततः। शुश्राव जपतां तत्र मन्त्रान् रक्षो गृहेषु वै स्वाध्याय निरतां शैव यातु दानान् ददर्श सः। रावणस्तव संयुक्तान् गर्जतो राक्षसानपि राजमार्गं समावृत्य स्थितं रक्षो गणं महत्। ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् गेजिनाम्बर वाससः। दर्भमुष्टिप्रहरणान् अग्निकुण्डायुधांस्तदा कूटमुद्गर पाणींश दण्डायुधरानपि एकाक्षणिक वर्णांश चलदेक पयोधरान् करालान् भुग्न वस्त्रांश विकटान् वामनांस्तथा धन्विनः खड्गिनश्चैव शतघ्नि सुमलायुधान् परिगोत्तमहस्ताश्च विचित्र कवचोज्ज्वलान् नाति स्थूलान् नातिकृशान् नातिदीर्घान् दीर्घाति ह्रस्वकान् नातिगौरान् नातिकृष्णान् नातिकुब्जान्न वामनान् विरूपान् बहुरूपांश सुरूपांश सुवर्चसः। ध्वजिनः पताकिनश्चैव ददर्श विविधायुधान् शक्तिवृक्षायुधान् शैव
पट्टिशाशानिदारिणः क्षेपनीपाशहस्ताशदश स महाकपिः सुग्रीवनस्त्वनुलिप्तांश वराभरणभूषितान् नानावेशसमायुक्तान् यथा स्वैरचरान् बहून् तीक्ष्णशूलधरान् शैव वज्रिणश्च महाबलान् शतसह साहस्रमव्यग्राम् आरक्षं मध्यमं कपिः रक्षोधिपतिनिर्दिष्टं ददर्शान्तः पुराग्रतः स तदा तद्गृदं गृहं दृष्ट्वा महाहाटकतोरणम् राक्षसेन्द्रस्य विख्यातम् अद्रिमूर्ध्नि प्रतिष्ठितं पुण्डरीकावसं साभिः परिकाभिः समावृतं प्राकारावृतमत्यन्तं ददर्श स महाकपिः त्रिविष्टपनिभं दिव्यं दिव्यनाद विनादितं व्याजिहेश ङ्गुष्टम् अद्भुतैश्च हयैस्तथा रथैर्यानैर्विमानैश्च तथा हयगजैशुभैः वारणैश्च चतुर्दन्तैः श्वेताभ्रणिचयोपमैः भूषितैरुचिरद्वारं मत्तैश्च मृगपक्षिभिः रक्षितं सुमहावीर्यै यातु दानैः सहस्रशः राक्षसाधिपतेर्गुप्तम् आविवेश गृहं कपिः सहेम जाम्बून दचक्रवालं महार्हमुक्ता मणिभूषितान्तं पराद्यकाला गुरुचन्दनार्हं सरावनान्तः पुरमाविवेश इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे चतुर्थः सर्गः।